प्रयुज्यन प्रयुज्येति प्रयुज्य विमुञ्चति विमुञ्चत्यप्रतिष्ठानः विमुञ्चतीति विमुञ्चति अप्रतिष्ठानो वै अप्रतिष्ठान इत्यप्रतिष्ठानः वै सः स भवति भवत्येतम् एतमेव एव वैश्वानरम् वैश्वानरम् पुनः पुनरागत्य आगत्यनिः आगत्येत्यागत्य निर्पपेत् अपेद्यम् यमेव एव प्रयुङ्क्ते प्रयुङ्क्ते तम् प्रयुङ्क्त इति प्रयुङ्क्ते तम् भागधेयेन भागधेयेन वि भागधेयेनेति भागधेयेन विमुञ्चति मुञ्चति प्रतिष्ठित्यै प्रतिष्ठित्यै यया प्रतिष्ठित्या इति प्रतिष्ठित्यै यया रज्ज्वा रज्जोत्तमाम् उत्तमाङ्गाम् उत्तमामित्युत्तमाम् गामायेत् आयेत्ताम् आयेदित्या अजेत् ताम् भ्रातृव्याय भ्रातृव्याय प्रहिणुयात् हिणुयान् निरृतिम् निरृतिमेव निरृतिमिति निरृतिम् एवास्मै अस्मै प्रहिणोति हिणोतीति हिणोति ऐन्द्रम् चरुम् निर्वपेत् वपेत् पशुरामः पशुकाम ऐन्द्राः पशुकाम इति पशुकामः ऐन्द्रा वै वै पशवः पशव इन्द्रम् इन्द्रमेव एव स्वेन स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति सः स एव एवास्मै अस्मै पशून् प्रयच्छति यच्छति पशुमान् पशुमानेव पशुमानिति पशुमान् एव भवति भवति चरुः चरुर्भवति भवति स्वात् स्वादेव एवास्मै अस्मै योनेः योनेः पशून् प्रजनयति जनयतीन्द्राय इन्द्रायेन्द्रियावते इन्द्रियावते पुरोडाशम् इन्द्रियावत इन्द्रियावते पुरोडाशमेकादशकपालम् एकादशकपालम् निः एकादशकपालमित्येकादशकपालम् निर्वपेत् वपेत् पशुकामः पशुकाम इन्द्रियम् पशुकाम इति पशुकामः इन्द्रियम् वै वै पशवः पशव इन्द्रम् इन्द्रमेव एवेन्द्रियावन्तम् इन्द्रियावन्तव्यस्वेन इन्द्रियावन्तमिति इन्द्रियावन्तम् स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति सः स एव एवास्मै अस्मा इन्द्रियम् इन्द्रियम् पशून् प्रयच्छति यच्छति पशुमान् पशुमानेव पशुमानिति पशुमान् एव भवति भवतीन्द्राय इन्द्राय घर्मवते घर्मवते पुरोडाशम् घर्मवत इति घर्मवते पुरोडाशमेकादशकपालम् एकादशकपालन्निः एकादशकपालमित्येकादशकपालम्
निर्वपेत् वपेत् ब्रह्मवर्चसकामः ब्रह्मवर्चसकामो ब्रह्मवर्चसम् ब्रह्मवर्चसकाम इति ब्रह्मवर्चसकामः ब्रह्मवर्चसम् वै ब्रह्मवर्चसमिति ब्रह्मवर्चसम् वै धर्मः धर्म इन्द्रम् इन्द्रमेव एव घर्मवन्तम् घर्मवन्तज्ञस्वेन घर्मवन्तमिति घर्मवन्तम् स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति सः स एवास्मिन् अस्मिन् ब्रह्मवर्चसम् दधाति ब्रह्मवर्चसमिति ब्रह्मवर्चसम् दधाति ब्रह्मवर्चसी ब्रह्मवर्चस्येव ब्रह्मवर्चसीति ब्रह्मवर्चसी एव भवति भवतीन्द्राय इन्द्रायार्कवते अर्कवते पुरोडाशम् अर्कवत इत्यर्कवते पुरोडाशमेकादशकपालम् एकादशकपालन्निः एकादशकपालमित्येकादशकपालम् निर्वपेत् वपेदन्नकामः अन्नकामोऽर्कः अन्नकाम इत्यन्नकामः अर्को वै देवानामन्नम् अन्नमिन्द्रम् इन्द्रमेव देवार्कवन्तम् अर्कवन्तज्ञस्वेन अर्कवन्तमित्यर्कवन्तम् स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति सः स एवास्मै अस्मान्नम् अन्नम् प्रयच्छति यच्छत्यन्नादः अन्नाद एव अन्नाद इत्यन्नादः एव भवति भवतीन्द्राय इन्द्राय घर्मवते पुरोडाशम् घर्मवत इति घर्मवतेः पुरोडाशमेकादशकपालम् एकादशकपालन्निः एकादशकपालमित्येकादशकपालम् निर्वपेत् वपेदिन्द्राय इन्द्रायेन्द्रियावते इन्द्रियावत इन्द्राय इन्द्रियावत इतीन्द्रियावतेः इन्द्रायार्कवते अर्कवते भूतिकामः अर्कवत इत्यर्कवतेः भूतिकामो यत् भूतिकाम इति भूतिकामः यदिन्द्राय इन्द्राय धर्मवते धर्मवते निर्वपति धर्मवत इति धर्मवतेः निर्वपति शिरः निर्वपतीति निवपति शिर एवास्य अस्य तेन करोति करोति यत् यदिन्द्राय इन्द्रायेन्द्रियावते इन्द्रियावत आत्मानम् इन्द्रियावत इतीन्द्रियावतेः आत्मानमेव एवास्य अस्य तेन करोति करोति यत् यदिन्द्राय इन्द्रायार्कवते अर्कवते भूतः अर्कवत इत्यर्कवतेः भूत एवान्नाद्ये अन्नाद्ये प्रति अन्नाद्य इत्यन्न अद्ये प्रतिष्ठति तिष्ठति भवति भवत्येव देवेन्द्राय इन्द्राय अगुंहोमुचे अगुंहोमुचे पुरोडाशम् अगुंहोमुच इत्यगुंहः मुचे पुरोडाशमेकादशकपालम् एकादशकपालन्निः एकादशकपालमित्येकादशकपालम् निर्वपेत् वपेद्यः यः पाप्मना गृहीतः गृहीतः स्यात् पाप्मा वै वा अगुंहः अगुंह इन्द्रम् इन्द्रमेव एवागुंहोमुचम् अगुंहोमुचज्ञस्वेन अगुंहोमुचमित्यगुंहः मुचम् स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति सः स एवैनम् पाप्मनः
मनो गुंहसः अगुंहसो मुञ्चतीन्द्राय इन्द्राय वैमृधाय पुरोडाशमेकादशकपालम् एकादशकपालम् निः एकादशकपालमित्येकादशकपालम् निर्वपेत्यम् यम् मृधः अभिप्रवेपेरन् राष्ट्राणि प्रवेपेरन्निति प्रवेपेरन् राष्ट्राणि अभिसमियुः समियुरिन्द्रम् समियुरिति समियुः इन्द्रमेव एव वैमृधग्स्वेन भागधेयेन भागधेयेनेति भागधेयेन उपधावति सः स एवास्मान्मृधः अपहन्ति हन्तीन्द्राय त्रात्रे पुरोडाशमेकादशकपालम् एकादशकपालम् निः एकादशकपालमित्येकादशकपालम् निर्वपेद्बद्धः बद्धो वा परियत्तो वा परियत्त इति परियत्तः वेन्द्रम् इन्द्रमेव एव त्रातारग्स्वेन भागधेयेनेति भागधेयेन उपधावति सः स एवैनम् त्रायते इन्द्रायार्काश्वमेधवते पुरोडाशम् अर्काश्वमेधवत इत्यर्काश्वमेधवते पुरोडाशमेकादशकपालम् एकादशकपालम् निः एकादशकपालमित्येकादशकपालम् निर्वपेत्यम् यम् महायज्ञो न महायज्ञ इति महायज्ञः उपनमेदित्युपनमेते वै महायज्ञस्येति महायज्ञस्य अन्त्ये अन्त्ये इत्यन्त्ये तनो इति तनो यदर्काश्वमेधाविन्द्रम् अर्काश्वमेधावित्यर्क अश्वमेधौ इन्द्रमेव एवार्काश्वमेधवन्तम् अर्काश्वमेधवन्तज्ञस्वेन अर्काश्वमेधवन्तमित्यर्काश्वमेधवन्तम् स्वेन भागधेयेनेति भागधेयेन उपधावति सः स अस्मा अन्ततो महायज्ञम् स्यावयति महायज्ञमिति महायज्ञम् स्यावयत्युपैनम् एनम् महायज्ञो नमति महायज्ञ इति महायज्ञः नमतीति नमति इन्द्रायान्मृजवे पुरोडाशम् अन्मृजव इत्यनो ऋजवे पुरोडाशमेकादशकपालम् एकादशकपालम् निः एकादशकपालमित्येकादशकपालम् ग्रामकाम इन्द्रम् ग्रामकाम इति ग्रामकामः इन्द्रमेव अन्मृजुग्स्वेन अन्मृजुमित्यनो ऋजुम् स्वेन भागधेयेनेति भागधेयेन उपधावति सः स एवास्मै सजातानिति सजातान् अनुकान् करोति अनुकानित्यनोकान् करोति ग्राम्येव एव भवतीन्द्राण्यै
इन्द्राण्यै चरुन्निः निर्वपेत् वपेत्यस्य यस्य सेना सघोषिता असघोषितेव असघोषितेत्यसंशिता इव स्यादिन्द्राणी वै सेनायै देवतेन्द्राणीमेव स्वेन भागधेयेनेति भागधेयेन उपधावति सा सैव एवास्य सेनागोंसं सर्गष्यति बल्बजानपि इध्मे यत्राधिष्कन्नान्यमेहते अधिष्कन्नेत्यधिस्कन्ना न्यमेहत्ततः न्यमेहदिति नी अमेहते ततो बल्बजा उदतिष्ठन् गवामेव एवैनम् येन न्यायमिति नी आयम् अभिनीयगाः अभिनीयेत्यभिनीय गावेदयति इन्द्राय मन्युमते मनस्वते मन्युमत इति मन्योमते मनस्वते पुरोडाशमेकादशकपालम् निः एकादशकपालमित्येकादशकपालम् निर्वपेत् सङ्ग्रामे संयत्ते सङ्ग्राम इति सङ्ग्रामे संयत्त इन्द्रियेण संयत्त इति संयत्ते इन्द्रियेण वै मन्युना मनसा सङ्ग्रामम् जयति सङ्ग्राममिति सङ्ग्रामम् जयतीन्द्रम् इन्द्रमेव मन्युमन्तम् मन्युमन्तमिति मन्योमन्तम् मनस्सन्तज्ञस्वेन भागधेयेनेति भागधेयेन उपधावति सः स अस्मिन्निन्द्रियम् मन्यम् मनो दधाति जयति तगुं सङ्ग्राममिति सङ्ग्रामम् एतामेव निर्वपेत् वपेद्यः यो हतमनाः स्वयं पापः हतमना इति हतमनाः स्वयं पाप इति स्वयं पापः इव स्यादेतानि हि वै वा एतस्मादपक्रान्तान्यथा अपक्रान्तानीत्यपक्रान्तानि अथैषः एष हतमनाः स्वयं पापः हतमना इति हतमनाः स्वयं पाप इन्द्रम् स्वयं पाप इति स्वयं पापः इन्द्रमेव मन्युमन्तम् मनस्वन्तमिति मन्योमन्तम् मनस्वन्तर्गस्वेन भागधेयेनेति भागधेयेन उपधावति सः स अस्मिन्निन्द्रियम् मन्यम् मनो दधाति न हतमनाः स्वयं पापः हतमना इति हतमनाः स्वयं पापो भवति स्वयं पाप इति स्वयं पापः भवति इन्द्राय धात्रे पुरोडाशमेकादशकपालम् निः एकादशकपालमित्येकादशकपालम् निर्वपेद्यः यः कामयेत दानकामाः
दानकामा मे दानकामा इति दानकामाः मे प्रजाः प्रजास्युः प्रजा इति प्रजाः स्युरिति इतीन्द्रम् इन्द्रमेव एव दातारम् दातारग्स्वेन स्वेन भागधेयेन भागधेयेनेति भागधेयेन उपधावति धावति सः स एव एवास्मै अस्मै दानकामाः प्रजाः दानकामा इति दानकामाः प्रजाः करोति प्रजा इति प्रजाः करोति दानकामाः अस्मै दानकामा इति दानकामाः अस्मै प्रजाः प्रजा भवन्ति प्रजा इति प्रजाः भवन्ति इन्द्राय प्रदात्रे पुरोडाशम् प्रदात्र इति प्रदात्रे पुरोडाशमेकादशकपालम् एकादशकपालन्निः एकादशकपालमित्येकादशकपालम् निर्वपेत् यस्मै प्रत्तमिव सत् सन्न न प्रदीयेतेन्द्रम् प्रदीयेतेति प्रदीयेत इन्द्रमेव एव प्रदातारम् प्रदातारग्स्वेन प्रदातारमिति प्रदातारम् स्वेन भागधेयेन भागधेयेनेति भागधेयेन उपधावति धावति सः स एवास्मै प्रदापयति दापयति इन्द्राय सूत्राम्ने पुरोडाशम् सूत्राम्न इति सूत्राम्ने पुरोडाशमेकादशकपालम् एकादशकपालन्निः एकादशकपालमित्येकादशकपालम् निर्वपेत् अपरुद्धो वा अपरुद्ध इत्यपरुद्धः अपरुध्यमानो वा अपरुध्यमान इत्यपरुध्यमानः इन्द्रमेव एव सूत्रामाणग्स्वेन सूत्रामाणमिति सूत्रामाणम् स्वेन भागधेयेनेति भागधेयेन उपधावति धावति सः स एवैनम् त्रायते अनपरुद्ध्यो भवति अनपरुद्ध्य इत्यनपरुद्ध्यः भवतीन्द्रः इन्द्रो वै सदृङ् देवताभिः सदृङ्गिति सदृङ् देवताभिरासीत् सः स न व्यावृतमगच्छत् व्यावृतमिति आवृतम् अगच्छत् सः स प्रजापतिमिति प्रजापतिम् उपाधावत् अधावत्तस्मै ऐन्द्रमेकादशकपालम् एकादशकपालन्निः एकादशकपालमित्येकादशकपालम् निरवपत् अवपत्तेन तेनैव अस्मिन्निन्द्रियमदधात् शक्वरीयाज्यानुवाक्ये शक्वरी इति शक्वरी याज्यानुवाक्ये अकरोत् याज्यानुवाक्ये इति याज्यानुवाक्ये अकरोत् वज्रो वै शक्वरी सः स एनम् वज्रो भूत्या ऐन्धसः सोऽभवत् अभवत्सः सोऽबिभेत् भूतः धक्ष्यतीति सः स प्रजापतिम् पुनः प्रजापतिमिति प्रजापतिम् पुनरुपाधावत् अधावत्सः स
प्रजापतिः प्रजापतिः शक्वर्याः प्रजापतिरिति प्रजापतिः शक्वर्या अधिरेवतीम् रेवतीर्निः निरमिमीत अमिमीत शान्त्यैः शान्त्या अप्रदाहाय अप्रदाहाय यः अप्रदाहायेत्यप्रदाहाय योऽयम् अलग्श्रियै श्रियै सन् समानैः सरङ्गिति समानैः स्यात् तस्मादेतम् ऐन्द्रमेकादशकपालम् एकादशकपालन्निः एकादशकपालमित्येकादशकपालम् निर्वपेत् तपेदिन्द्रम् इन्द्रमेव स्वेन भागधेयेनेति भागधेयेन उपधावति धावति सः स अस्मिन्निन्द्रियम् दधाति रेवती पुरोणवाक्या भवति पुरोणवाक्येति पुरः अनुवाक्या भवति शान्त्या अप्रदाहाय शक्वरी अप्रदाहायेत्यप्रदाहाय शक्वरी याज्या वज्रः वज्रो वै शक्वरी सः स एनम् वज्रः वज्रो भूत्या इन्धे भवत्येव एवेत्येव नर्तुना देवाः वसवस्त्रिवृता स्तुतम् रथन्तरेण तेजसा अविरिन्द्रेवयो दधुः ग्रीष्मेण देवा ऋतुना पञ्चदशे स्तुतम् यशसा बलम् अविरिन्द्रेवयो दधुः ऋषाभिर्ऋतुना इत्याहोने सप्तदशे स्तुतम् वैरूपेण विशौजसा अविरिन्द्रेवयो दधुः आरदेनर्तुना देवाः एकविगुंशर्षभस्तुतम् वैराजेन श्रिया श्रियम् हरिरिन्द्रेवयो दधुः हेमन्तेनर्तुना देवाः मरुतस्त्रिणवे स्तुतम् फलेन शक्वरी सह हविरिन्द्रेवयो दधुः शिरेणर्तुना देवाः त्रयस्त्रिपुंशे स्तुतम् सत्येन